श्लोकं पश्यन्तु पुनः एकवारं किञ्चित् पुनः स्मारयामि। लक्ष्मीकटाक्षवीक्षाभिः अनुक्षणरसोदयं मन्दमन्दस्मितं वन्दे मुकुन्दं मुखचन्दिरम् इति एकः पाठः। मुकुन्दमुखचन्दिरम् इति अपरः पाठः। उभावपि पाठौ कविनैव सूचितम्। पाठान्तरं तु न अन्येन केनचित् कृतं, किन्तु कविनैव अत्र पाठान्तरं सूचितमस्ति। अर्थवर्णनं केनचित् कर्तुं शक्यं वा? प्रयत्नः क्रियताम्। कुलपतयः सद्यः अत्र आगताः। अस्माकं भागधेयमेव एतत्। अत्र शिबिरार्थिनः कथं शिक्ष्यन्ते, कथं शिक्षणीयाः इति ता अपि जानीयुः। तस्मात् अत्र प्रयत्नः क्रियताम्। प्रयत्नस्तु श्लाघास्पदं। भवतु कन्नडದಲ್ಲಿ ಅದು ಆಗೋದಿಲ್ಲ. ಅನ್ವಯವನ್ನು ಗಮನಿಸಬೇಕು. ಯಾವ ಪದ ಎಲ್ಲಿ ಅನ್ವಯಿಸ್ತಾ ಇದೆ, ಅದರ ಸಂಬಂಧ ಅದು ಹೇಗೆ ಲಗತ್ತಾಗ್ತಾ ಇದೆ ಅಂತ ನೋಡಿದ್ರೆ ಗೊತ್ತಾಗುತ್ತೆ. ಇಲ್ಲದೇ ಇದ್ರೆ ತುಂಬ ಭಾಗಗಳು ಬಿಟ್ಟು ಹೋಗುತ್ತೆ, ಮತ್ತು ಬೇರೆ ಏನು ಓದ್ತಾ ಇದ್ದೀರಿ ಅಂತ ಆಗ್ಬಿಡತ್ತೆ. ಈ ಪದ್ಯ ಓದ್ದಾಗಿರಲ್ಲ, ನಿಮ್ಮ ಮನಸ್ಸಿನಲ್ಲಿ ಇರೋದನ್ನು ನೀವು ಇಲ್ಲಿ ಹೊಂದಿಸ್ತಾ ಇದ್ದೀರಿ ಅಂತ ಆಗ್ಬಿಡತ್ತೆ ಅಲ್ವಾ? ಇಲ್ಲ ಸರಿಯಾಗಿದೆ. ನೀವು ನಿಮ್ಮ ಪ್ರಯತ್ನ ನಮಗೆ ಅದು ಒಪ್ಪಿಟ್ವೆ. ಪ್ರಯತ್ನ ಮಾಡಿ ಚೆನ್ನಾಗಿದೆ, ಅದು ತೊಂದರೆ ಇಲ್ಲ. ಲಕ್ಷ್ಮಿಯ ನೋಡುವಿಕೆಯಿಂದ ಲಕ್ಷ್ಮಿಯ ಕಟಾಕ್ಷ ನೀವು ಬಿಟ್ವಿ ಕೆಲವು ಭಾಗ. ಲಕ್ಷ್ಮೀ ವೀಕ್ಷ ಆಗಬೇಕು. ಲಕ್ಷ್ಮೀ ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿ ಅಂತಿದೆ. ಕಟಾಕ್ಷ ಅಂದ್ರೆ ನೀವು ಗ್ರಹಿಸ್ತಿಲ್ಲ ಅಂತ. ಕುಡಿಗಣ್ಣೋಟ. ಲಕ್ಷ್ಮಿಯ ಕುಡಿಗಣ್ಣ ನೋಟದಿಂದ ನೋಡಲ್ಪಡುತ್ತಿರುವಂತಹ ಮುಕುಂದನ ಚಂದಿರ ಅಂದ್ರೆ ಅನುಕ್ಷಣ ರಸೋದಯವಿದೆ. ಪ್ರತಿಯೊಂದು ಕ್ಷಣದಲ್ಲಿಯೂ ಕೂಡ ಹೊಸದಾದ ರಸಗಳ ಉದಯವಾಗ್ತಾ ಇದೆ. ಆಗ್ತಾ ಇರುವ ಮಂದ ಸ್ಮಿತಂ ಬಂದೆ. ಅದು ಮುಂದೆ ಬರೆಯಲು ಅನ್ವಯಿಸಿ ಮೊದಲಲ್ಲಿ ಮುಕುಂದ ಮುಖಚಂದಿರಂ. ಮುಕುಂದನ ಮುಖಚಂದಿರ ಅಂತಂದ್ರೆ ಮುಖವು ಚಂದ್ರದ ಹಾಗಿದೆ. ಅಂತಹ ಮುಕುಂದನ ವದನ ಅದು ಹಸಿತ ಮಂದಸ್ಮಿತವಾಗಿದೆ. ಮಂದಸ್ಮಿತವಾಗಿ ಅಂದ್ರೆ ಮುಗುಳು ನಗೆ ಆ ಮುಖದಲ್ಲಿದೆ. ಅಂತಹ ಮುಖವನ್ನು ಹೊಂದಿರುವಂತಹ ಮುಕುಂದನಿಗೆ ನಮಸ್ಕರಿಸುತ್ತೇವೆ. ವದಿ ಅಭಿವಾದನ ಸ್ತುತ್ಯೋ ಇತಿ ವರ್ತತೆ. ಸ್ತೌಮೀತಿ ತಾದೃಶಂ ಮುಖಚಂದಿರಂ ಸ್ತೌಮೀತಿ ವಿವರಣೆ. ಒಮ್ಮೆ ನಾನು ಹೇಳ್ತೇನೆ, ಗಮನಿಸಿ. ನೀವು ಹೇಗೆ ಗಮನಿಸಬೇಕು ಅಂದರೆ, ನಾನು ಯಾವುದು ಬಿಟ್ಟು ಬಿಡುತ್ತೇನೆ ಅದನ್ನು ನೆನಪಿಸಬೇಕು. ನೀವು ಇದು ಬಿಟ್ಟೋಯ್ತು ಅಂತ ಹೇಳುವಾಗಿರ್ಬೇಕು. ಗೊತ್ತಾಯ್ತಾ? ಲಕ್ಷ್ಮೀ ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿ ಇಲ್ಲಿ ತೃತೀಯ ವಿಭಕ್ತಿ ಇದೆ ನೋಡಿ, ಅದನ್ನು ಗಮನಿಸಬೇಕು. ಇಲ್ಲ ನೀವು ಹೌದು. ಮುಕುಂದ ಮುಖಚಂದಿರವನ್ನ ನೋಡಿ ಲಕ್ಷ್ಮಿಯ ಹುಡುಗಣ್ಣ ನೋಟದಿಂದ ಆಕೆಗೆ ಪ್ರತಿ ಕ್ಷಣದಲ್ಲೂ ಹೊಸ ರಸದ ಅನುಭವವಾಗಿ ಇರುವಂತಹ ಮುಕುಂದನಿಗೆ ನಮಸ್ಕಾರ ಮಾಡ್ತೀವಿ. ಇರಲಿ, ನಾನು ವಿವರಿಸ್ತೇನೆ. ಲಕ್ಷ ನೀವು ಯಾವುದು ಒಂದು ಮುಕ್ಕಾಲು ಭಾಗ ಅದು ರೀಚ್ ಆಗಿದೆ. ಕೆಲವು ಅಂದರೆ ಮುಖ್ಯವಾದ ಒಂದು ಭಾಗ ಬಿಟ್ಟಿದೆ. ಅದು ಯಾವ್ದು ಬಿಟ್ಟಿದೆ ಅಂತ ಗೊತ್ತಾಗತ್ತೆ. ಈಗೆಲ್ಲ ಹಾಗೆ ಆಯ್ತು, ಕೊಟ್ಕೊಂಡು ಈ ಮೊದಲು ಪ್ರಕರಣ ನಮ್ಮ ಮನಸ್ಸಿಗೆ ಬಂದುಬಿಡಬೇಕು. ನೀವು ಪದವನ್ನು ಕೇಳುವಾಗ ಇಲ್ಲಿ ಏನು ನಡೀತಾ ಇದೆ ಅಂತ. ಮುಕುಂದ ಮತ್ತು ಲಕ್ಷ್ಮಿ ಇಬ್ಬರು ಅಕ್ಕಪಕ್ಕ ಕೂತ್ಕೊಂಡಿದ್ದಾರೆ. ಈಗ ಎದುರುಗಡೆ ಕೂತ್ರೆ ಏನಾಗುತ್ತೆ? ಕಟಾಕ್ಷ ಇಲ್ಲ, ನೇರವಾದ ದೃಷ್ಟಿ ಆಗ್ಬಿಡತ್ತೆ ಅಲ್ವಾ? ಕಟಾಕ್ಷ ಆಗಬೇಕಿದ್ರೆ ಎಡಗಡೆಗೂ ಬಲಗಡೆಗೂ ಕೂತಿರ್ಬೇಕು. ಎಡಗಡೆ ಕೂತ್ಕೊಳ್ಳೋದು ಒಂದು ಸಮಯ, ಬಲಗಡೆ ಕೂತ್ಕೊಳ್ಳೋದು ಒಂದು ಸಮಯ, ಅದು ಗೊತ್ತಿರಬೇಕು ಕವಿ ಆದವನಿಗೆ. ಲಕ್ಷ್ಮಿ ಎಡಗಡೆಯಲ್ಲಿ ಯಾವಾಗ ಕೂತ್ಕೊಳ್ತಾಳೆ,
ಬಲಗಡೆಯಲ್ಲಿ ಯಾವಾಗ ಕೂತ್ಕೊಳ್ತಾಳೆ ಅನ್ನೋದು ಗೊತ್ತಿರಬೇಕು. ಅದು ಶಯನ ಭೋಜನದಲ್ಲಿ ಎಡಗಡೆಗೆ, ಉಳಿದ ಸಂದರ್ಭಗಳಲ್ಲೆಲ್ಲ ಬಲಗಡೆಗೆ. ಅದು ಹಾಗೊಂದು ಕ್ರಮ ಇದೆ. ಆದ್ದರಿಂದ ಈಗ ಈ ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿ ಅನುಕ್ಷಣ ರಸೋದಯಂ ಅಂತಿದೆಯಲ್ಲ, ನೀವು ಅದನ್ನು ಕವಿ ನಮ್ಮ ಇಚ್ಛೆಗೆ ಬಿಟ್ಬಿಟ್ಟಿದ್ದಾನೆ. ಅದು ಯಾವ ಕಡೆ ಅಂತ ಹೇಳ್ತಾ ಇಲ್ಲ. ಎಡಗಡೆ ಕೂತ್ಕೊಳ್ಳಿ, ಬಲಗಡೆ ಕೂತ್ಕೊಳ್ಳಿ, ಇವನು ನೋಡೋದು ಕಟಾಕ್ಷ ವೀಕ್ಷ, ಲಕ್ಷ್ಮಿ ಇವನನ್ನು ನೋಡೋದು ಕೂಡ ತೆರೆಗಣ್ಣಿನಿಂದ. ಯಾವ್ದಲ್ಲ ತೆರೆಗಣ್ಣೋಟ, ಕುಡಿಗಣ್ಣೋಟ, ಇದನ್ನೆಲ್ಲ ನಾವು ಕನ್ನಡದಲ್ಲಿ ಹೇಳ್ತೇವೆ. ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿ. ಇಲ್ಲಿ ಒಂದೊಂದು ಪದವನ್ನು ನಾವು ಗಮನಿಸಿರಬೇಕು. ಲಕ್ಷ್ಮೀ ಸಕಲ ಲಕ್ಷಣ ಯುಕ್ತ. ಲಕ್ಷ್ಮೀ ಹೀಗೆ ನಾಮಧೇಯ. ಲಕ್ಷ್ಮಿ ಎನ್ನುವುದು ಹೆಸರು. ಅವಳಿಗೆ ಹೆಸರು ಯಾಕೆ ಬಂತು ಅಂತ ಕೇಳಿದ್ರೆ ಎಲ್ಲ ಲಕ್ಷಣ ಒಳಲಿದೆ. ಇತರತ್ರ ಸ್ತ್ರೀಷು ಕತಿಪಯಾನ್ಯೇವ ಲಕ್ಷಣಾನಿ ಸಂಭವಂತಿ, ಸರ್ವಲಕ್ಷಣಾನಿತು ಲಕ್ಷ್ಮ್ಯಾಮೇವ ಸಂಭವಂತಿ ಇತಿ ಕೃತ್ವಾ ಸಾ ಲಕ್ಷ್ಮೀ ಇತಿ ವ್ಯಪದಿಶ್ಯತೆ. ಲಕ್ಷ್ಮೀ ಅಂದರೆ ಕೇವಲ ಕ್ಷಕಾರದ ಒಂದು ಪ್ರೀತಿಯಿಂದ ಬಳಸಿದ್ದಲ್ಲ, ಸಾಕೂತವಾದ ವಿಶೇಷಣ. ಲಕ್ಷ್ಮೀ ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿ. ಒಂದೇ ನೋಡ್ತಾಳೆ, ಒಮ್ಮೆ ನೋಡಿದ್ದಲ್ಲ. ಜೊತೆ ಕೂತ್ಕೊಂಡಿದ್ದಾರೆ, ಅವಳು ಬೇರೆ ಕಡೆ ನೋಡ್ತಾನೆ ಇಲ್ಲ. ಮುಕುಂದನ ಮುಖವನ್ನು ನೋಡ್ತಾ ಇದ್ದಾಳೆ ಅವಳು. ಮುಖ ಬಹುಶಃ ಎದುರುಗಡೆ ಪರಿವಾರದವರು ಇರಬೇಕು. ಇದ್ದಾಗ ಅವನ ಮುಖದಲ್ಲಾಗುವ ಪಲ್ಲಟಗಳು, ಭಾವಾಂತರಗಳು ಅದನ್ನು ಗ್ರಹಿಸೋದಕ್ಕೆ ಅವಳು ಏನು ಮಾಡ್ತಾ ಇದ್ದಾಳೆ ಅಂದರೆ, ನೇರವಾಗಿ ತಿರುಗಿ ನೋಡೋಕ್ಕಾಗೋಲ್ಲ. ಗಂಡ ಹೆಂಡತಿ ಆಗಿದ್ದರೂ ಕೂಡ ಜನ ಇದ್ದಾಗ ಹಾಗೆ ನೋಡ್ತಾ ಇರೋಕ್ಕಾಗತ್ತಾ? ಹಾಗೆ ನೋಡೋಕ್ಕಾಗೋಲ್ಲ. ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿ. ಅವಳು ಯಾವಾಗ ನೋಡ್ತಾಳೋ ಆಗಲೆಲ್ಲ ಅನುಕ್ಷಣ ರಸೋದಯಂ. ಅವಳ ನೋಟ ಒಂದು ಕ್ಷಣದಲ್ಲಿ, ಪಶ್ಚಾತ್ ಕ್ಷಣದಲ್ಲಿ, ಅದರ ಮುಂದಿನ ಕ್ಷಣದಲ್ಲಿಯೇ ಇವನಲ್ಲಿ ರಸೋದಯವಾಗ್ತಾ ಇದೆ. ಯಾವುದರಲ್ಲಿ? ಮುಖ ಚಂದಿರದಲ್ಲಿ. ಮುಖ ಚಂದಿರನ್ ಅಂತಿದೆಯಲ್ಲ, ಆ ಮುಖ ಚಂದಿರನಲ್ಲಿ ರಸೋದಯವಾಗ್ತಾ ಇದೆ. ಅದು ಅನುಕ್ಷಣಂ. ವೀಕ್ಷಾಭಿ ಅನುಕ್ಷಣಂ ರಸೋದಯ. ಅಂತಹ ಆ ರಸೋದಯವಾಗುತ್ತಾ ಇರುವ, ರಸದ ಒಂದು ಹುಟ್ಟು ಆಗುತ್ತಾ ಇರುವಂತಹ ಮುಖಚಂದಿರನ್, ಮುಖಚಂದ್ರವನ್ನು, ಮುಖಚಂದ್ರನಿಗೆ ಅಥವಾ ಮುಖಚಂದ್ರನನ್ನು ಒಂದೇ ಸ್ತುತಿಸುತ್ತೇನೆ. ಇದು ಹೇಗಿದೆ ಅಂತ ಕೇಳಿದರೆ, ಅವಳು ನೋಡಿದಾಗ ರಸೋದಯ ಆಯ್ತಲ್ಲ, ಅದರ ಅನುಭವ, ರಸೋದಯದ ಅನುಭವ ಯಾವುದು ಅಂತ ಕೇಳಿದ್ರೆ ಮಂದ ಮಂದಸ್ಮಿತಂ. ತುಂಬ ಚೆನ್ನಾಗಿದೆ ಈ ಪದ. ಮಂದಂ ಮಂದಂ ಸ್ಮಿತಂ ಅಂತ ಹೇಳಲಿಲ್ಲ, ಮಂದ ಮಂದಸ್ಮಿತಂ ಸಮಾಸ ಮಾಡಿದ್ದಾರೆ. ಒಂದು ಸ್ಮಿತ ಅಂದರೆ ಮಂದಹಾಸ, ಮುಗುಳು ನಗು, ಮುಗುಳು ನಗು ಅಂತ ಹೇಳ್ಬೋದು. ಮುಗುಳು ನಗು, ಆ ಮುಗುಳು ನಗು ಅಂತ ಹೇಳೋದಕ್ಕೆ ಒಂದು ಬೇರೆ ಸೌಂದರ್ಯ ಇದೆ, ನೀವು ಗಮನಿಸಬೇಕು. ಗೊತ್ತಾಯ್ತಲ್ವಾ? ಈ ಮುಗುಳು ನಗು ಒಂದೇ ಇದ್ರೂ ಕೂಡ ಅದು ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ ಅಲೆ ಯಾಕೆ ಬರ್ತಾ ಇದೆ ಅದನ್ನು ತಿಳಿಸಬೇಕಾಗಿದೆ. ಮಂದ ಮಂದ ಸ್ಮಿತಂ, ಅಲೆಯಾಗಿ ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ ಅಷ್ಟಷ್ಟೇ ಬಿಚ್ಕೊಳ್ತಾ ಇದೆ ನಗು. ಮಂದ ಮಂದ ಸ್ಮಿತಂ ಮುಕುಂದ ಮುಖ ಚಂದಿರಂ, ಅದು ಒಂದೇ ಸ್ತೌನಿ ಎನ್ನುವುದು ಒಂದು ಅಭಿಪ್ರಾಯ. ಈಗ ಮುಕುಂದಂ ಅಂತ ತಗೊಂಡ್ರೆ ಮುಕುಂದಂ ಒಂದೇ ಅಂತ ಮಾಡೋದು. ಇದೇ ಅರ್ಥವನ್ನು ಹೇಳುವಾಗ ಮುಖಚಂದಿರಂ, ಮಂದ ಮಂದ ಸ್ಮಿತಂ, ಅನುಕ್ಷಣ ರಸೋದಯಂ ಎಲ್ಲ ಮುಖಕ್ಕೆ ಹೇಳಬಹುದು, ಅಥವಾ ಮುಕುಂದರಿಗೆ ವಿಶೇಷಣವನ್ನು ಕೊಡೋದು. ಗೊತ್ತಾಯ್ತು? ಮುಕುಂದರಿಗೆ ಹೇಳ್ಬಿಡ್ಬೋದು ಅದನ್ನು. ಆಗ ಇದರ ವ್ಯುತ್ಪತ್ತಿ ಇದೆಲ್ಲ ಹೇಗೆ ಬರುತ್ತೆ ಅಂತಂದರೆ, ರಸೋದಯ ಆಗ್ತಾ ಇರೋದು ಎಲ್ಲಿ ಅಂತ ಕೇಳಿದ್ರೆ ಮುಖಚಂದ್ರನಲ್ಲಿ ಅಂತ ಹೇಳಿದ್ರೆ ಒಂದು ಸ್ವಲ್ಪ ವಿಮರ್ಶೆ ಬೇಕಾಗತ್ತೆ. ಯಾಕೆಂದ್ರೆ ಚಂದ್ರೋದಯ ಆದಾಗ ರಸೋದಯ ಆಗೋದು ಎಲ್ಲಿ? ಸಮುದ್ರದಲ್ಲಿ ರಸೋದಯ. ಆದ್ದರಿಂದ ಚಂದ್ರ ರಸಕಾರಕನೇ ಹೊರತು ರಸೋದಯವನ್ನು ಚಂದ್ರನಲ್ಲಿ ಹೇಗೆ ಹೇಳುದು ಅಂತ ಕೇಳಿದರೆ ಪ್ರತಿಫಲಿತವಾಗಿ ಹೇಳಬೇಕು. ಈಗ ಹಾಗಲ್ಲ, ರಸೋದಯಂ ಎನ್ನುವುದನ್ನು ನೇರವಾಗಿ ಮುಕುಂದನಲ್ಲೇ ಅನ್ವಯಿಸ್ಬೋದು. ಅವನಲ್ಲಿ ರಸೋದಯ, ರಸ ಅದರ ರಾಗ. ಅವಳು ಕಟಾಕ್ಷ ವೀಕ್ಷಣೆಯನ್ನು ಮಾಡಿದಾಗಲೆಲ್ಲ ಇವರಲ್ಲಿ ಹೊಸ ಹೊಸ ಆಸೆಗಳು ಹುಟ್ಟುತ್ತಾ ಇದೆ. ಅನುಕ್ಷಣ ರಸೋದಯಂ ಮುಕುಂದಂ ಮುಖಚಂದಿರಂ, ಅವನ ಮುಖ ಚಂದ್ರನ ಹಾಗಿದೆ ಅಂತ. ಈಗ ಚಂದ್ರನ ಹಾಗೆ ಅಂತ ಒಂದು ಲುಪ್ತೋಪಮ
ಗರ್ಭವಾದಂತಹ ಒಂದು ಬಹುರಿ ಸಮಾಸ ಮಾಡಿದರೆ ಅವಾಗ ಏನಾಗುತ್ತೆ, ಅದರಿಂದ ಇನ್ನಷ್ಟು ಅಭಿಪ್ರಾಯಗಳು ಬೇರೆ ಬರುತ್ತೆ. ಮುಖಂ ಚಂದಿರಂ ಇವ ಯಸ್ಯ ಸಹ ಮುಖಚಂದಿರ ತಂ ಮುಖಚಂದಿರಂ ಮುಕುಂದಂ ವಂದೇ. ಆಗ ನಾನು ಒಂದೇ ಎನ್ನುವುದಕ್ಕೆ ಅಭಿವಾದಯ ಅಂತ ಹೇಳೋದು. ಅಂತಹ ಮುಕುಂದನಿಗೆ ನಮಸ್ಕಾರ ಮಾಡ್ತೇನೆ ಅಂತ ನೋಡಿ. ಎರಡೂ ಧಾತ್ವರ್ಥವನ್ನು ಬಳಸ್ಕೊಳ್ಬೋದು, ಎರಡು ರೀತಿಯ ವ್ಯಾಖ್ಯಾನವೈದಿಲ್ಲ. ಮತ್ತು ರಸ ಪ್ರಕ್ರಿಯೆಯ ದೃಷ್ಟಿಯಿಂದಲೂ ಕೂಡ ಇಲ್ಲಿ ಒಂದು ಶೃಂಗಾರವೆಂಬುದು, ಒಂದು ಸಾತ್ವಿಕ ಶೃಂಗಾರವೆಂಬುದು ಇಲ್ಲಿ ವ್ಯಕ್ತವಾಗ್ತದೆ, ಸೂಚಿತವಾಗ್ತಾ ಇದೆ. ಸಾತ್ವಿಕ ಶೃಂಗಾರ ತುಂಬ ಚೆನ್ನಾಗಿದೆ. ಅಯಂ ಶ್ಲೋಕ ಅತ್ಯಂತ ಸುಂದರೋ ವರ್ತತೆ. ಅತ್ರ ತು ಮುಕುಂದಸ್ಯ ತತ್ರ ಏವಂ ಲಕ್ಷ್ಮ್ಯಾಃ ಗಾಢಃ ಸಂಬಂಧಃ ಯः ವರ್ತತೆ ಸಹ ರಸೋದಯೇನ ಅತ್ರ ವರ್ಣಿತಃ. ತಸ್ಮಾತ್ ಅಯಂ ಶ್ಲೋಕಃ ಅತ್ಯಂತ ಸುಂದರೋ ವರ್ತತೆ, ಸರ್ವದಾ ಮನಸ್ಸಿ ಸ್ಥಾಪನೀಯಃ ಅಯಂ ಶ್ಲೋಕಃ. ಭೀಮನಕೋಣೆ ಭಾಸ್ಕರಭಟ್ಟಾನಾಂ ರಚನಾ ಇಯಂ ವರ್ತತೆ. ಶ್ಲಾಘಾಸ್ಪದಮೇವ ಲಕ್ಷ್ಮೀಕಟಾಕ್ಷವೀಕ್ಷಾಭಿಃ ಅನುಕ್ಷಣರಸೋದಯಂ ಮಂದ ಮಂದಸ್ಮಿತಂ ವಂದೇ ಮುಕುಂದಂ ಮುಖಚಂದಿರಂ ಇದು ಐದು ಶ್ಲೋಕ. ಅಂದರೆ ಅದನ್ನು ಹಾಗೆ ಅನುಭವಿಸೋದನ್ನು ಅಭ್ಯಾಸ ಮಾಡಬೇಕು ನೀವು. ಅವಾಗ ನಿಮಗೆ ಆ ಪದದ ಔಚಿತ್ಯ ಗೊತ್ತಾಗತ್ತೆ. ಓ, ಈ ಪದ ಸರಿ ಇದೆ, ಈ ಪದ ಸರಿ ಇಲ್ಲ. ನೋಡಿ, ಇಲ್ಲಿ ಎಲ್ಲ ಪದಗಳು ಈ ವೀಕ್ಷಾ ಎಂಬ ಶಬ್ದವನ್ನು ನೋಡಿ. ವದಾಮಿ ಈಕ್ಷಾ ಇತ್ಯುಕ್ತೌ ದೃಷ್ಟಿಃ ಇತಿ ವರ್ತತೆ ಖಲು. ತತ್ರ ದೃಷ್ಟೌ ಕಶ್ಚನ ವಿಶೇಷಃ ಅತ್ರ ಅಭಿದಿತ್ಸಿತಃ. ಲಕ್ಷ್ಮ್ಯಾಃ ದೃಷ್ಟೌ ಕಃ ವಿಶೇಷಃ ಇತ್ಯುಕ್ತೌ ತದ್ವಕ್ತವ್ಯ. ಅನುರಾಗ ಸಹಿತ ಈಕ್ಷಾ ವರ್ತತೆ ಲಕ್ಷ್ಮ್ಯಾಃ. ಅಯಂ ಅನುರಾಗಃ ವಿ ಇತಿ ಉಪಸರ್ಗೇಣ ಅತ್ರ ಬುಬೋಧಯಿಷಿತಃ. ತಸ್ಮಾತ್ ಕಟಾಕ್ಷ ವೀಕ್ಷಾಭಿಃ ಪರಿತಃ ಜನಾಃ ಸಂತಿ ಇತ್ಯಪಿ ಇದಾनीम् ಆವೇದ್ಯತೆ ಕಟಾಕ್ಷಪದೇನ. ಸಾಕ್ಷಾತ್ द्रष्टुं न पारयति इति नार्थः. तथा समुदाचारो नास्ति. भार्या भर्तारं साक्षात् पश्येत् इति समुदाचारो नास्ति. सर्वदा सा कटाक्षमेव वीक्षिपेत् भर्तरि, तथा समुदाचारो वर्तते. तस्मात् लक्ष्मी कटाक्ष वीक्षाभिः अनुक्षणरसोदय. अत्र अनु इति उपसर्गः अत्यन्तं प्रबलो वर्तते. अनुक्षणमिति पश्चात् कदाचित् तत्र मुकुन्दे रसोदयः भवति चेत् स्वारस्यं नास्ति. यस्मिन् क्षणे वीक्षा भवति तदुत्तरस्मिन् क्षणे एव अविलम्बेन तत्र रसः उदीयात्, तत्र उदेति इति कृत्वा अनुक्षणरसोदयं मन्दमन्दस्मितम्. अत्रापि स्वारस्यं वर्णितं. मन्दमन्दस्मितं वन्दे मुकुन्दमुखचन्दिरम् इति. अत्र अयं विशिष्टः प्रयोगः चन्दिरमिति. चन्द्रः इति प्रसिद्धः प्रयोगः वर्तते. चन्दिरः इत्यपि प्रयोगः वर्तते. कवीनाम् इष्टः अयं प्रयोगः, कवीनाम् अत्यन्तम् इष्टः. अन्यत्र भाषासु सत्यं चन्दिर इति तत् भाषान्तरे तु इन्दिरा इति वर्तते सत्यम्. एकम् अन्यं विषयम् अहं ज्ञापयितुम् इच्छामि. अवश्यं. तत्र विष्णोः वाचकानि पदानि बहूनि सन्ति. विशेषतः अत्र मुकुन्दः. मुकुन्दः इति शब्दस्य कोऽर्थः? मुकुः इति मोक्षः. मुकुन्दशब्देन मोक्षः मुकुं ददाति इति मुकुन्दः. एवञ्च सः साधारणः तत्र लक्ष्म्या न वीक्ष्यते. जगते सर्वेभ्यः भक्तेभ्यः यः मोक्षं ददाति तादृशं वीक्षते. अत एव तस्य स्मितम्. इयं तु मां केवल शृङ्गारभावेन वीक्षते. अहं तु सर्वस्मै लोकाय मोक्षं दातुं प्रवृत्तः. अतः तस्य स्मितं भवति. अतः न केवलम् अनुप्रासानुरोधेन मुकुन्द इति मुकुन्द इति पदं प्रयुक्तम्, अपि तु साकूतमेव लक्ष्म्याः दृष्टौ अहं तस्याः प्रियः, किन्तु लोकस्य दृष्ट्या
अहं मोक्षदः तथापि इयम् एवम् आलोचयति इति कृत्वा तस्य मन्दस्मितं मुखे जायते इति मुकुन्दशब्दस्य विशेषः। इदानीम् आचार्याणां विवरणं श्रुतवतः मम अन्यत् अत्र उपस्थितमस्ति। तत्र तु लक्ष्मीस्तु सर्वेषां लक्ष्यमिति लक्ष्मी सत्यं लक्ष्मीस्तु सर्वेषां माता माता तत्र अपत्यानि न जहाति सर्वदा अपत्यानि माता गृह्णात्येव यदा तु भर्ता उपस्थितः तदानीं सर्वाणि अपत्यानि त्यक्तवती अत एव मुकुन्दः इदानीं सर्वेषां मोक्षदानार्थमेव उद्युक्तः मुकुन्दः किञ्चिदिव मन्दमन्दस्मितं धत्ते तस्मादेव इयं तु माता सती सर्वाण्यपत्यानि त्यक्तवती अहं तु पिता अस्मि न त्यजामि किन्तु मुक्तिमेव अनुगृह्णामि इति मन्दमन्दस्मितं मुकुन्दमिति इति तथा वर्णयितुं शक्यते। अतः बहवः अर्थाः रोमाञ्चः अनुभूतः मया सत्यं रोमाञ्चः अनुभूतः एकमेव पद्यं तत्र बहूनां कृते बहून् अनुभवान् तत्र ददाति इति अयम् एकः विशेषः काव्यस्य अयं महिमा काव्यस्य अयं महिमा वर्तते। अत्र विशेषतः रसोदयशब्दः प्रयुक्तः रसोदयशब्दः प्रयुक्तः तत्र कालिदासव्यासयोः एकः संवादः जातः इति कथा वर्तते। क्वचित् व्यासमहर्षेः प्रतिमा वर्तते तादृश प्रतिमां दृष्ट्वा तस्य कुक्षिः लम्बिता आसीत् लम्बोदरः आसीत् तत् स्पृष्ट्वा कालिदासः वदति अयं चकारकुक्षिः इति। चकाराः बहवः प्रयुज्यन्ते व्यासेन महाभारते एकैकमपि विषयं वक्तुं द्रौपदी धर्मराजस्य पत्नी भीमस्य च पत्नी अर्जुनस्य च पत्नी नकुलस्य च पत्नी सहदेवस्य च पत्नी भीमस्य इयं भ्रातृजाया इत्यादिकम् एकैकमपि चकारेण सह वदति स्म चकारकुक्षिः इति। तदा तादृशः प्रश्नः कृतः तस्मै चकारं विना भवान् वक्तुं शक्नोति वा इति। तदा सः उक्तवान् द्रौपद्याः पाण्डुतनयाः पतिदेवरवल्लभाः पतिदेवरभावुकाः न देवरो धर्मराजः सहदेवो न भावकः। तत्र सर्वे सम्बन्धाः वर्णिताः चकारः न प्रयुक्तः। पञ्चापि पतिदेवरभावकाः भवन्ति। केवलम् अपवादः कः इति चेत् सहदेवः भावः न भवति। किमर्थमिति चेत् स एव कनिष्ठः। धर्मराजः देवरः न भवति कस्मात् स एव ज्येष्ठः। तदानीं पृच्छते तं प्रति एवं वदसि वा त्वं तर्हि अहं त्वाम् एकं प्रश्नं पृच्छामि इति व्यासः वदति। भारतं चेक्षुदण्डं च सिन्धुमिन्दुं च वर्णय एकं पादं प्रदास्यामि इति। तत्र भारतग्रन्थः वर्णनीयः इक्षुदण्डः सः वर्णनीयः समुद्रः वर्णनीयः भारतञ्च इक्षुदण्डं सिन्धुः इति समुद्रः इन्दुञ्च चन्द्रश्च वर्णनीयः एकं पादं प्रदास्यामि। त्रयः पदाः मया कथिताः एकेन पादेन एते चत्वारः अपि वर्णनीयाः इति। तदानीं कथ्यते प्रतिक्षणरसोदयम् प्रतिपर्वरसोदयम् इति उच्यते। रसोदयशब्दः तत्र प्रयुक्तः। तत्र भारते पर्वणि पर्वणि अन्यः रसः कथ्यते इति प्रतिपर्वरसोदयम्। इक्षुदण्डे एकैकः भागः पर्वशब्देन कथ्यते तस्मात् प्रतिपर्वरसोदयम्। सिन्धुः समुद्रः
पर्वणि पर्वणि पौर्णमास्याम् अमावास्यञ्च तत्र रसस्य जलस्य उदयः भवति इति कृत्वा प्रतिपर्व रसोदयः। इन्दुः चन्द्रः प्रतिपर्वापि प्रतिपूर्णमासे तस्य रसोदयः तनोदयः जायते इति तत्र रसोदयशब्दः तत्र प्रयुक्तः इति पञ्चदशकलाः तत्र सम्मिलिताः भवन्ति खलु। रसोदयः तनोदयः भवति। तादृशः शब्दः भीमभट्टैः अत्र प्रयुक्तः इति तस्मर्यते। तत्र व्यासवाक्येपि स्वारस्यमस्ति। एकं पादं प्रदास्यामि इति वदतः व्यासमहर्षेः अयमभिप्रायः। तेन पादेन यदि काव्यं न स्यात् तर्हि एकं पादं प्रदास्यामि इति। पादाघातः क्रियते इति पन्थात्मानं कृतं। सत्यम्। एकं पादं प्रदास्यामि प्रतिपर्व रसोदयः इत्युक्तौ तत्र व्यासस्यापि महान् आनन्दो जातः इति कथा वर्तते तत्र। अत एव सः तपसि एकपादेव स्थितः व्यासः। अस्तु, अनुवर्तयामः वा? ತಕ್ಷಣ ಬಂದು ನೀವು ಮಾಡಿ अन्यदेकं पद्यमुपादाय तत्र स्वारस्यं किञ्चित् वर्णयामि। पुनः पश्चात् इमे विद्वांसः रामकृष्णाः तत्र छन्दोविषयम् अनुवर्तयन्ति। एवम् अस्माभिः अत्र आयोजना कृता। ಏನು ಬೇಡಪ್ಪ ಥಂಡಿ ಇದೆ, ಕಾಲು ಹೀಗೆ ಮೇಲೆ ಬರ್ತಾ ಇದೆ. ಹೌದು ಸರಿ. ಅದ್ರ ಮೇಲೆ ಅದ್ರ ಮೇಲೆ ಇಷ್ಟೊಂದು ವಿಚಾರ ಎಲ್ಲ ತುಂಬಾ ಥಂಡಿ ಇದೆ, ಕಾಲು ಮುಟ್ತಾ ಇಲ್ಲ ನಿಮಗೆ. चिन्तयति कुशलते विवेके ರಾಜು ಅಲ್ಲೇ ಕೂತ್ಕೊಂಡಿರಪ್ಪ. ಮೈಕ್ ಬೇಕಿದ್ದಾಗ ಆನ್ ಮಾಡಿ ಪಕ್ಕ ಕೊಡುವಂತ ಒಂದು ಚೇರ್ ಹಾಕೊಂಡು ಕೂತ್ಕೊಂಡಿದ್ದೀನಿ. अयमपि प्रसिद्धः श्लोकः। इदं पद्यमपि प्रसिद्धमेव। रात्रिर्गमिष्यति भविष्यति सुप्रभातं भास्वानुदेश्यति हसिष्यति पङ्कजश्रीः इत्थं विचिन्तयति को जगते द्विरेफे हा हन्त हन्त नलिनी गज उज्जहार। प्रायः भवद्भिः सर्वैः श्रुतमिदं स्यात् पद्यं। लिखित्वा स्थाप्यताम्।
परन्तु अस्य पद्यस्य निर्माता कविः कः इति न ज्ञायते। अतः अविज्ञातकविकर्तृकमिदं पद्यमित्येव व्यवहरन्ति सर्वे। परन्तु नाम न ज्ञातं तत्र काव्यं तु सम्यगेव वर्तते, रमणीयमेव पद्यं। शृणोषि वा? ಪದವಿಭಾಗಂ ದರ್ಶಯಿತು. ಒಂದು ದುಂಬಿಯ ಕತೆ, ದುಂಬಿಯ ಸ್ಥಿತಿಯನ್ನು ಹೇಳ್ತಾ ಇದ್ದಾರೆ. ಒಂದು ದುಂಬಿ ರಾತ್ರಿ ಕಳೀತದೆ, ಬೆಳಿಗ್ಗೆ ಆಗ್ತದೆ. ಹಾಗೆ ಹೇಳೋದಕ್ಕಿಂತ ಆಯಾ ಪದಕ್ಕೆ ಸರಿಯಾದ ಪದವನ್ನು ಹೇಳಿದ್ರೆ ಒಳ್ಳೆಯದು. ರಾತ್ರಿ ಕಳೆಯಲಿದೆ, ಅದು ನಮಗೆ ಆ ಭವಿಷ್ಯತ್ ಕಾಲ ಗೊತ್ತಾಗಬೇಕಲ್ಲ. ಹೌದು, ರಾತ್ರಿ ಕಳೆಯಲಿದೆ. ಹೌದು, ಇದನ್ನು ತುಂಬ ಬೇರೆ ಬೇರೆ ಕನ್ನಡ ಕವಿಗಳೆಲ್ಲ ಬಹಳ ಚೆನ್ನಾಗಿ ಅನುವಾದ ಮಾಡಿದ್ದಾರೆ. ಇದನ್ನು ನೀವು ಅದನ್ನು ಗಮನಿಸಬೇಕು. ಬೆಳಿಗ್ಗೆ ಆಗ್ತದೆ, ಬೆಳಗು ಆಗಲಿದೆ. ಬೆಳಗು ಆಗಲಿದೆ. ಸೂರ್ಯನು ಉದಯಿಸಲಿದ್ದಾನೆ. ಸೂರ್ಯನು ಅರಳಲಿದ್ದಾನೆ. ಸೂರ್ಯನು ಅರಳಲಿದ್ದಾನೆ, ಉದಯಿಸಲಿದ್ದಾನೆ. ಸೂರ್ಯನು ಉದಯಿಸಲಿದ್ದಾನೆ. ಈ ಕಮಲವು ವಿಕಸ ಆಗ್ತದೆ. ಕಮಲವು ಅರಳಲಿದೆ. ಕಮಲವು ಅರಳಲಿದೆ. ಹೀಗೆ ಇತ್ತಂ ವಿಚಿಂತ್ಯ, ಹೀಗೆ ಯೋಚಿಸುತ್ತಿರುವ ಕೋಶಗತೆ ವಿರೇಖೆ. ಕೋಶ ಅಂದ್ರೆ ಕಮಲದ ಒಳಗಿರುವಂತಹ ಪುಷ್ಪ ಪಾತ್ರದ ಒಳಗಿರುವಂತಹ ದುಂಬಿ ಹೀಗೆ ಯೋಚಿಸುತ್ತಿರಲು ಈ ಭಾವಸಪ್ತಮಿ ಅಂತ ಕೇಳಿಲ್ವಾ ನೀವು? ಯೋಚಿಸುತ್ತಿರಲು ಹಾ ಹಂತ ಹಂತ ನಳಿನಿ ಗಜ ಉಜ್ಜಹಾರ. ನಳಿನೀಂ ಗಜ ಉಜ್ಜಹಾರ. ಅಯ್ಯೋ, ಅಲ್ಲಿ ಆನೆಯು ಕಮಲವನ್ನ ಕಿತ್ತು ಹಾಕಿದೆ. ಕಮಲ ಹಾಕಿಲ್ಲ, ನಳಿನಿ. ನಳಿನಂ ಅಂದ್ರೆ ಕಮಲ. ನಳಿನಿ ಅಂತಂದ್ರೆ ಕಮಲಗಳು ಇರ್ತಕ್ಕಂಥ ಸರೋವರ. ಅಷ್ಟೊಂದು ಕಮಲಗಳ ಗುಂಪಿಗೆ ನಳಿನಿ ಅಂತ. ನಳಿನೀಂ ಗಜ ಉಜ್ಜಹಾರ, ಅದನ್ನ ಕಿತ್ತು ಎಸೆಯಿತು ಅಂತ. ಆ ಇಡೀ ಕಮಲಗಳ ಗುಂಪನ್ನ ಕಿತ್ತು ಎಸೆಯಿತು. ಗುಂಪದ ಇಡೀ ಸರೋವರನ್ನೇ ಧ್ವಂಸ ಮಾಡಿಬಿಡ್ತು. ಇದನ್ನು ಕಾವ್ಯ ಅಂತ ಭಾವಿಸೋದು ಹೇಗೆ ನಾವು ಅಂದರೆ ಅದನ್ನು ನೋಡ್ಬೇಕೀಗ. ನಮಗದು ಬಹಳ ಮುಖ್ಯವಾದದ್ದು. ರಾತ್ರರ್ಗಮಿಷ್ಯತಿ ಭವಿಷ್ಯತಿ ಸುಪ್ರಭಾತಂ. ಮುಂದಾಗುವಂತಹ ಶುಭವನ್ನು ಹೇಗೆ ಚಿಂತನೆ ಮಾಡ್ತಾ ಇದೆ ಅಂತ. ಈಗ ಒಂದು ಕೋಶ ಅಂತಂದರೆ, ಕೋಶ ಶಬ್ದಕ್ಕೆ ಎರಡು ಅರ್ಥ ಇದೆ. ಕೋಶ ಅಂದರೆ ಪುಷ್ಪ ಪಾತ್ರ, ಕೋಶ ಅಂದರೆ ಕಾರ, ಸೆರೆ ಅಂತಲೂ ಅರ್ಥ ಆಗತ್ತೆ. ಅಥವಾ ಕೋಶ ಶಬ್ದಕ್ಕೆ ಸೆರೆ ಎಂಬುದು ವಾಚ್ಯಾರ್ಥವಾಗದೇ ಇದ್ದರೂ ಅದು ಸೂಚಿತವಾದ ಅರ್ಥ ಅದೇ ಆಗತ್ತೆ. ಕೋಶ ಗತೆ ದ್ವಿರೇಫೆ, ದ್ವಿರೇಫ. ಈ ದ್ವಿರೇಫ ಶಬ್ದವು ಕೂಡ ತುಂಬ ಸಶಕ್ತವಾಗಿದೆ. ಎರಡು ರೇಫ ಇರೋ ಪದ ಯಾವುದು? ಭ್ರಮರ. ಆದ್ದರಿಂದ ಇದಕ್ಕೆ ಲಕ್ಷಿತ ಲಕ್ಷಣ ಅಂತ ಶಾಸ್ತ್ರದಲ್ಲಿ ವಿಚಾರ ಮಾಡಿದ್ದಾರೆ. ವಿರೇಫ ಪದ ಭ್ರಮರ ಎಂಬ ಪದವನ್ನು ನೆನಪಿಗೆ ತರತ್ತೆ, ಭ್ರಮರ ಪದ ದುಂಬಿಯನ್ನು ನಮ್ಮ ನೆನಪಿಗೆ ತಂದುಕೊಡತ್ತೆ. ಸಂಸ್ಕೃತೇನ ವಿವರಣೋದಿ ಸತ್ಯ ಬಹವಸ್ತು ತತ್ರ ಕಾರಣಾಟಾಃ ಸಂತಿ ते पूर्वम् अवबुद्धेरं पश्चात् अनुवदामि इत्येतत् मध्ये मध्ये विवृणोमि. सರಿ. ದ್ವಿರೇಖೆ ಕೋಶಗತೆ ದ್ವಿರೇಖೆ. ಆ ಪುಷ್ಪಪಾತ್ರೆಯೊಳಗೆ ಸೆರೆಯಾದಂತಹ ಭ್ರಮರವು ಇತ್ತಂ ವಿಚಿಂತಯತಿ. ಅದು ಹೇಗೆ ಚಿಂತನೆ ಮಾಡ್ತಾ ಇದೆ ಅಂತಂದರೆ, ರಾತ್ರಿರ್ಗಮಿಷ್ಯತಿ ಭವಿಷ್ಯತಿ ಸುಪ್ರಭಾತಂ. ಇಲ್ಲಿ ಎರಡು ಅಂಶಗಳನ್ನು ಹೇಳಿದರು. ರಾತ್ರಿಸ್ತು ಪ್ರಾಪ್ತಾ ವರ್ತತೆ, ಸಾ ಅಪಗಚ್ಚೇತ್. ಸುಪ್ರಭಾತಂತು ನ ಪ್ರಾಪ್ತಂ ಪರಂತು ಪ್ರಾಪ್ಸ್ಯತೆ. ಅಚಿರಾತಿ ಸುಪ್ರಭಾತಂ ಪ್ರಾಪ್ಸ್ಯತೆ. ರಾತ್ರಿ ಪ್ರಾಪ್ತ ಪರಂತು ಝಟಿತಿ ನಾಪಯಾತಿ. ಅತಃ ರಾತ್ರಿರ್ಗಮಿಷ್ಯತಿ ಭವಿಷ್ಯತಿ ಸುಪ್ರಭಾತಂ. ಲಕಾರವನ್ನು ಗಮನಿಸಿ, ಯಾವುದು ಇವತ್ತಾಗೋದಿಲ್ಲ, ಅದೆಲ್ಲ ನಾಳೆ ಆಗೋದು.
ಈ ರಾತ್ರಿ ಕಳೆಯುವವರೆಗೂ ಇವತ್ತಿರತ್ತೆ, ಇವತ್ತಾಗೋದಿಲ್ಲ. ಅಂದರೆ ಅನದ್ಯತನ ಭವಿಷ್ಯತ್, ನಮಗೆ ಅದು ಬಹಳ ಮುಖ್ಯ. ಅದು ಇವತ್ತಾಗೋದಿಲ್ಲ, ಆದರೆ ಅಲ್ಲಿವರೆಗೆ ಕಾಯ್ತಾ ಇರಬೇಕು. ರಾತ್ರಿರ್ಗಮಿಷ್ಯತಿ ಭವಿಷ್ಯತಿ ಸುಪ್ರಭಾತಂ. ಸುಪ್ರಭಾತಂ ಅತ್ಯಂತಮಪೇಕ್ಷಿತಂ ಪ್ರೇಕ್ಷಿತಂ ತತ್ರ ಭ್ರಮರಸ್ಯ ಇತಿ ಕಥಂ ಜ್ಞಾಯತೆ? ಸುಪ್ರಭಾತಮಿತಿ. ಸುಪ್ರಭಾತಂ ತತ್ರ ಭವಿಷ್ಯತಿ ಭಾಸ್ವಾನುದೇಶ್ಯತಿ. सूर्य पर्याये तत्र बहूनि पदानि सन्ति, परन्तु भास्वान् इति वस्तुतः गाढे तमसि निलीनः भ्रमरः, तस्य भाः अत्यन्तम् अपेक्षितं, भाः अत्यन्तम् अपेक्षितं, तस्य प्रकाशः अपेक्षितः, तस्मात् भास्वानुदेश्यति. तदानीं किं भवति? परिणामस्तु कथं भवति इति चेत् हसिष्यति पंकजश्रीः. पंकजश्रीः इति तत्र पंकजस्य भ्रमरस्य च कश्चन सम्बन्धो वर्तते. पंकजं सदा भ्रमरान् आकर्षति. भ्रमरास्तु स्वभावतः भ्राम्यन्ति भ्रामयन्ति च. ते भ्राम्यन्ति. पुष्पात् पुष्पाण्यटन्ति भ्रमराः, अटनशीलाः खलु. तस्मात् भ्रमराः तत्र भ्राम्यन्ति एवं भ्रामयन्त्यपि अन्यान्. तथा तेषां स्वभावो वर्तते. हसिष्यति पंकजश्री, हासं करिष्यति नाम विकासं तत्र प्राप्नोति. अतः हसिष्यति पंकजश्रीः इति वर्तते. तत्र पंकजलक्ष्मीः विकसति इति तत्र तावान् अनुरागः वर्तते भ्रमरस्य, तावान् अनुरागः. अत एव तत्र निबद्धः. तत्र मकरन्दलिप्सया समागतः भ्रमरः पुष्पपात्रे निगडितो वर्तते. हसिष्यति पंकजश्रीः. तत्र यदि पंकजश्रीः इति नोच्येत तदा हसिष्यति इत्यनेन अन्वयः न भवति. हासः न स्यात्. ये सत्यं सत्यं न भवति. सत्यं विकसति इति स्यात्. सत्यं सत्यं हसिष्यति इति तत्र लक्ष्म्याः अन्वये एव तस्मात् शोभा. नो चेत् हासः तत्र न अन्वितो भवति, नान्वितो भवति, विकसितः भवति इति वक्तव्यं. तदानीं हसिष्यति पंकजश्रीः इत्थं विचिन्तयति. कोश विचिन्तयति इत्यत्रापि उपसर्गः अत्यन्तं प्रबलः वर्तते. विविधं चिन्तयति इति, न एकविधं चिन्तयति भ्रमरः, विविधं चिन्तयति. इत्थं विचिन्तयति कोशगते द्विरेफे हा हन्त हन्त नलिलिङ्गज उज्जहार. ಅಯ್ಯೋ ಛೇ ಛೇ, ಇಡೀ ಆ ಕಮಲದ ಸಹಿತವಾಗಿರೋ ಇಡೀ ಕೊಳವನ್ನು ಧ್ವಂಸ ಮಾಡಿಬಿಡ್ತಲ್ಲ ಆನೆ ಅಂತ. ತದಾನಿಂ ತತ್ರ ಘಾತಃ ಕೀದೃಶಃ ಅತ್ರ ಉಪರತಃ ಇತಿ ತತ್ರ ಮಹಾಂತಂ ಶೋಕಂ ಕವಿಃ ಅನುಭವತಿ. ಶೋಕಮಪಿ ವಾಚ್ಯಮರ್ಯಾದಯ ವಕ್ತಿ. ಇಲ್ಲಿಯವರೆಗೆ ಈ ಪದ್ಯ ಎಷ್ಟು ಒಂದು ಘನಿಷ್ಠವಾದ ಪ್ರಭಾವವನ್ನು ಮಾಡಿದ್ಯೋ ಅದು ಸ್ವಲ್ಪ ಕಡಿಮೆ ಆದಾಗ ಅನಿಸುತ್ತೆ ನಮಗೆ. ಹಾ ಹಂತ ಹಂತ ಅಯ್ಯೋ ಅಯ್ಯೋ ಅಂತಂದರೆ ಏನಾಗುತ್ತೆ ಅಂತಂದರೆ ಒಬ್ಬ ನಟನೆ ಮಾಡುವವನಿದ್ದಾಗಿರಬೇಕು, ಅವನು ದುಃಖವನ್ನು ಅನುಭವಿಸಬೇಕು ಅನ್ನೋದು ಅದು ಮುಖ್ಯ ಅಲ್ಲ. ನೋಡುವವ್ರಿಗೆ ದುಃಖ ಆಗ್ತಾ ಇರಬೇಕದು. ಅವನೇ ಅಡೋಕೆ ಶುರು ಮಾಡಿಬಿಟ್ರೆ ಪಾಪ ಅವನಿಗೊಂದು ಖರ್ಚು ಕೊಡಿ ಅಂತ ಹೇಳುವಾಗ ಆಗ್ಬಿಡತ್ತೆ ಅಲ್ವಾ? ಅಲ್ಲೆಲ್ಲೋ ಒಂದು ಕಡೆಗೆ ಕವಿಯಲ್ಲಿ ಒಂದು ನ್ಯೂನತೆಗೆ ಏರ್ಪಟ್ಟ ಹಾಗೆ ಸಹೃದಯನಿಗೆ ಅನಿಸ್ಬಿಡತ್ತೆ. ಹಾ ಹಂತ ಹಂತ ಕವಿರೇವ ತತ್ರ ಶೋಚತಿ ಖಲು ತಥಾ ನ ಸ್ಯಾತ್. ನಲಿನೀಂ ಗಜ ಉಜ್ಜಹಾರ ಅಸ್ಯ ಪದ್ಯಸ್ಯ ಪಾದಾಂತರಂ ಮಯಾ ಕಲ್ಪಿತಂ ತದೇವ ಇದಾनीं ತತ್ ವಿಪಕ್ಷಿ ಅಲ್ಲಿದೆ.
ಬೇಡ ಬೇಡ ತೊಗೊಂಡ್ರೆ ಕೂತ್ಕೊಂಡು ಗಟ್ಟಿಗೆ ಅಲ್ಲಿ पादान्तरं मया अत्र एवम् उपकल्पितमस्ति। अस्य पादान्तरस्य मया अत्र लिखितस्य पादस्य तत्र समालोचनं प्रवर्तता। पङ्काकुलाय जनिता गजशौण्डलीला इति। अत्र गुणाः भवन्ति, गुणा एव भवन्ति इति न मम आग्रहः। दोषाः अपि भवेयुः, दोषाः भवेयुः, परन्तु अत्र प्राप्तस्य पद्यस्य समीकरणे एकः यत्नः आहितः मया, प्रयत्नः कृतः। अयं प्रयत्नः फले ग्रहिर्भवति वा न वा इति तत्र चिन्तनं प्रवर्तता। प्रथमतः तत् वर्ण्यतामपेक्षया अन्तिमस्य पादस्य विशिष्टस्य अर्थः कः भवति? अत्र ये पदार्थाः कविना निर्दिष्टाः त एव पदार्थाः मयापि स्वीकृताः। अत्र नलिनी इति सरसः खलु, तत्र नलिनवतः सरसः उपादानमस्ति, तस्मात् सरः मया उपात्तमत्रापि, सरोवरं तु उपात्तमेव। तत्र तु पङ्काकुलता सम्पादिता। अत्र तु पूर्वत्र पद्ये मानसं पङ्कमेव आसीत्, इदानीं तु भौतिकं पङ्कमुपात्तं। पङ्काकुलाय जनिता, जनिता इति अत्र ण्यन्तप्रयोगः, न जाता इति जनिता। केनचित् तत्र गुप्तेन विधिना इति अर्थः स्मरणीयः। गुप्तेन विधिना अत्र जनिता गजशौण्डलीला इति। शुण्ड इति शुण्ड इत्युच्यते खलु तत्। शौण्डशब्दः निपुणार्थेऽपि अस्ति खलु। निपुणार्थे अक्षयशौण्डः इत्यादि। अत्र शुण्डायाः सत्यं इयं शौण्डी शौण्डी लीला, शौण्डी शौण्डलीला, गजशौण्डलीला। अत्र आचार्याणाम् अभिप्रायः एषः वर्तते यत् काव्ये स्वारस्यं व्यङ्ग्यवृत्त्या उपस्थापनीयं। हा हन्त हन्त इति कविः वाच्यवृत्त्या एव सः उपस्थापितवान् अस्ति। तत्र दुःस्थितिः नलिन्याः दुरवस्था, पुनश्च नलिन्याः दुरवस्था, पुनश्च तद्गतस्य द्विरेफस्यापि दुरवस्था या वर्तते सा तावत् तत्र वाच्यवृत्त्या एव कविना उक्ता। तस्मात् हेतोः तत् इतोपि तन्न यत् व्यङ्ग्यत्वं यद्वर्तते तत् तावत् इतोपि पूर्णतया यदि सम्पादनीयं तर्हि हा हन्त हन्त इत्येतावन्तं भागं ततः अपनीय तत्स्थाने अन्यत् किञ्चित् यदि निवेश्यते तर्हि इतोपि औत्तम्यं सेत्स्यति इति तेषाम् अभिप्रायः। तत्र काव्यं त्रिधा वर्ण्यते: ध्वनिकाव्यं, गुणीभूतव्यङ्ग्यकाव्यं, चित्रकाव्यम् इति। ध्वनिकाव्यं तत्र भवति यत्र कविः रसभावतदाभासादीन् वाच्यमर्यादया न कथयति, अपि तु केवलं ध्वनिना सूचयति, व्यञ्जनावृत्त्या सूचयति। तत्र उत्तमं काव्यं ध्वनिकाव्यम् इति कथयन्ति। यत्र तु पूर्वं सूचनया यः अर्थः कथयितुम् इष्टः सः कविना स्वोक्त्या यदि पुनः कथ्यते
तदानीं गुणीभूतव्यङ्ग्यम् इति व्यङ्ग्यार्थः यः उक्तः सः गुणी भवति, मुख्यः यः सः गुणीक्रियते इति कृत्वा मध्यमं काव्यं भवति। यदि सर्वमपि वाच्यरूपतया एव कथ्यते तर्हि तदतीव साधारणम् अधमकाव्यम् इति भवति। तत्र हन्तशब्दः कोशे हन्त इति दैन्ये, हन्त इति खेदे इति वदन्ति। खेदार्थेपि भवति, हर्षार्थेपि भवति। अत्र खेदार्थे सः प्रयुक्तः, यः सः व्यभिचारिभावः खेदः इति। तादृशव्यभिचारिभावानां स्थायिभावानां रसानां च सूचना एव कर्तव्या, न कदापि वाच्यतया तत् कथनीयम् इति आलङ्कारिकाणां मर्यादा वर्तते। अतः कारणात् उत्तमत्वकाव्यस्य एतादृशस्य मनोहरस्य काव्यस्य स्वयं कविः हन्ता हन्ता इति तत्र दुःखस्य स्वपदेन यदि वर्णयति तदानीं साधारणकाव्यत्वं भवति। तथा मा भूदिति कृत्वा भट्टारकैः एवं पङ्काकुलाय जनिता गजशौण्डलीला एवञ्च दुःखमिति पदं वाच्यतया नोक्तम्, अतः तत् सूचितमिति कृत्वा काव्यस्य उन्नतीकरणं जातम् इति भट्टाः अस्माभिः अभिनन्दनीयाः। इतः परं मन्मित्राणि रामकृष्णपेजत्तायि महोदयाः अनुवर्तयन्तु पाठम्। सुप्रभातं क्षणामः आचार्येभ्यः। आहत्य अभिप्रायः अयम् अस्ति आचार्याणां यत् अस्माभिः पद्यप्रायेण काव्यपठनावसरे वयं काव्यं पठामः, न तु आस्वादामहे। अतः काव्यरसास्वादः तत्र प्रत्यक्ष कविभिः महाकविभिश्च प्रत्यक्षरं प्रतिपदं प्रत्यक्षरं तत्र केचन अर्थाः तत्र व्यक्ताः भवन्ति। ते सर्वेप्यर्थाः अस्माभिः यदा मनसि क्रियन्ते तदानीं तस्य स्वारस्यम् अस्माभिः अधिकं प्राप्तं भवति। अतः काव्यरसास्वादः नाम यथा ऐस् क्रीम् अस्माभिः आस्वाद्यते तथा, न तु ओदनं यथा भुन्महे न तथा। अतः तया धियापि अस्माभिः प्रवर्तनीयं भवतु। इदानीं किञ्चिदिव छन्दस्सम्बद्धं किञ्चित् अत्र प्रस्तुते। तत्र मन्दाक्रान्ता प्रसङ्गे जलधिषडगैः इति किञ्चित् कश्चित् अंशः प्रस्तुतः। अयं नियमः यत् मन्दाक्रान्तायां प्रतिपादं 17 अक्षराणि भवन्ति। जलधिषडगैः इत्यनेन किमुच्यते तत्र ज्ञायते किल? कैः एतानि लक्षणानि ज्ञातपूर्वाणि सन्ति। किञ्चित् हस्तम् उपरि कुर्वन्तु, हस्तमुन्नयन्तु। अस्तु, तत्र मन्दाक्रान्ता जलधिषडगैः भौनतौ ताद्गुरु चेत्। तत्र जलधयः 4, चतुस्समुद्रपरिवेष्टिता पृथ्वी इति प्राञ्चं कथयन्ति। पर्यन्तायै जलधि 6 अगाः इति 4, 6, 7 चेति त्रेधा विभागः क्रियते। एवञ्च मन्दाक्रान्तायां यदि कश्चित् किमपि रचयति तदानीं तत्र यथा कश्चित् कान्ता विरहगुरुणा, तत्र कान्ता वस्तुतः कश्चित् कान्ता विरहगुरुणा इत्येव समासः, परन्तु कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः इत्यत्र अयम् अभिप्रायः वर्तते यत् चतुर्णां वर्णानाम् अनन्तरं तत्र यतिः, इदं यतिः इति यतिनियमः इत्युच्यते।
यतिर्नाम का यतिर्विच्छेद संज्ञक अथवा विरामस्थानम् इत्यपि किञ्चित् वक्तुं शक्यते। एवञ्च तस्मिन् स्थाने कश्चन शब्दः समाप्तः भवेत्, कश्चन शब्दः तत्र अवसितः भवेत्, न तु पदम् अग्रेपि अनुवर्तेत, परन्तु कश्चन शब्दः तत्र अवसितः भवेत्। यथा कश्चित् कान्ता विरहगुरुणा इत्यस्ति, तस्मिन् स्थाने कश्चित् पञ्चानन इति, पञ्चाननः नाम कः? सिंहः। तत्रापि भवति, भवतु, अन्यदेव कश्चित्, अथवा एतदेव भवतु, कान्तारः अस्ति खलु, कश्चित् कान्ता, तत्र कान्तारः इत्यस्ति विपिनार्थकः, कश्चित् कान्ता कश्चित् कान्ता रगहन, अथवा कश्चित् कान्ता विषय, कश्चित् कान्ता रविषय, कान्तार विषये, कश्चित् कान्ता रविषय इति रविषय रतः इति क्रियते चेत् अयं दोषाय। अत्र कः दोषः अस्ति? यतिभङ्गः कृतः इति कथयामि। अवगतं खलु? अतः यतिस्थाने कश्चन शब्दः अवसितः भवेत्। इदं समस्तं पदं कान्ता विरह गुरु इति शब्दत्रितयं वर्तते अस्मिन् समस्तपदे, किञ्च तत्र कान्ता इति यः शब्दः समाप्तः तत्र तन्नाम यतिस्थाने अयं शब्दोऽपि अवसितः वर्तते। अतः वीक्षतां, कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तङ्गमितमहिमा, तत्रापि अस्तं कश्चन शब्दः समाप्तः। गमितमहिमा वर्षभोग्येन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु। एतावत्पर्यन्तम् अस्माभिः चर्चितानि यानि वृत्तानि सन्ति, यथा इन्द्रवज्र, उपेन्द्रवज्र, उपजातिः, रथोद्धत, इन्द्रवंश, वंशस्थम्, एतेषु वृत्तेषु अस्माभिः यतिविषयः न चर्चितः। किमर्थं न चर्चितः? तत्र यतिप्रसङ्गः नास्ति। यतः तानि निर्यतिकानि वृत्तानि, यतिविरहितानि वृत्तानि। अस्मिन् सदस्यपि यतिनियमः नास्ति, यतिप्रसङ्गः नास्ति। एतानि निर्यतिकानि वृत्तानि इत्युच्यते। इन्द्रवज्र, उपेन्द्रवज्र, उपजातिः, एवं वसन्ततिलक, एतेषु यतिस्थानम् इति तथा न वर्तते। यानि अन्यानि वृत्तानि, यथा मालिनी इति किञ्चित् वृत्तं वर्तते। मालिन्याः किञ्चित् उदाहरणं स्मर्यते। न खलु बाणः सन्निपात्यो यमस्मिन् पठितं। कानि काव्यानि पठितानि ततः एव उदाहरामः। किं काव्यं पठितं सर्वैः? अत्र सामानाधिकरण्यं किमपि अस्ति वा? किं काव्यं पठितं? चम्पूरामायणं पठितं। किं बालकानां पठितं? हस्तान्तरं किं काव्यं पठितं? काव्यं पठितं। अस्तु, अन्यत् किमपि शाकुन्तलं पठितं? न खलु बाणः स्मर्यते। चतुर्थाङ्कः पठितः। अथ सरसिजयोने राज्ञया, एवमेवं मालिनी वृत्तस्य अथ सरसिजयोनेः, तत्रापि यतिस्थानं, तत्र मालिन्यां तावत् भोगिलोकैः, भोगिनः सर्पाः अष्ट, ननन ननन नाना इति। मम तु तदेव नकारः आगच्छति। ननन ननन नाना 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 इति। एतानि यत्यन्तभागः अष्टभिरक्षरैः सम्पन्नः भविष्यति। अवशिष्टः भागः इतोपि स्वारस्यं नाम मालिन्याः मन्दाक्रान्तायाश्च
अन्तिमं खण्डम् एतान्येव एषैव अनुपूर्वि 7 नान नाना नाना इति एतावान् भागः अस्ति खलु अयं भागः अन्तिमानि सप्ताक्षराणि मालिनी शालिनी मन्दाक्रान्ता स्रग्धरासु शालिनी इति किञ्चित् वृत्तं मालिनी इत्यपरं वृत्तं मन्दाक्रान्ता इति पुनः किञ्चित् स्रग्धरा इति अन्यत् किञ्चित् एतेषु चतुर्षु वृत्तेषु इतोपि अन्येषु केषुचित् वृत्तेषु इदं घटते तदुत्तरत्र द्रक्ष्यामः अद्य मास्तु एवञ्च एतानि 7 अक्षराणि समानानि भवन्तः आद्यानि 4 अन्तिमानि 7 च गृह्णन्ति चेत् शालिनी वृत्तं सम्पन्नम् एतत् ज्ञायते खलु शान्ताकारं भुजगशयनं ज्ञायते खलु अस्तु पठन्तु किं वृत्तं तत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं यति सहितमेव पठन्तु शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं लक्ष्मीकान्तं कमलनयनं योगिवृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। इदानीम् एकम् एक्ससैज् दास्यामि तत्रत्यानि मध्यगतानि 6 अक्षराणि अपहाय पठन्तु तदेव पद्यं शान्ताकारं पद्मनाभं सुरेशं विश्वाधारं मेघवर्णं शुभांगं लक्ष्मीकान्तं योगिभिर्ध्यानगम्यं वन्दे विष्णुं सर्वलोकैकनाथं। शालिनी सम्पन्ना शालिन्या सार्था शालिनी सम्पन्ना। एतादृशं चित्रकाव्येषु तावत् गर्भकविता इत्युच्यते। एकस्मिन् वृत्ते वृत्तान्तरेण पद्यान्तरं तन्नाम निगूह्यते चेत् गर्भकविता इत्युच्यते भवति। इदानीं शालिनी अपि ज्ञाता अस्माभिः नाना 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 आविर्भूतज्योतिषां ब्राह्मणानां सिद्धं ह्येतद्वाचि वीर्यं द्विजानां बाह्योर्वीर्यं यत्तु तत्क्षत्रियाणाम् इति उत्तररामचरिते प्रयोगः। सिद्धं ह्येतत् वाचि वीर्यं द्विजानां बाह्योर्वीर्यं यत्तु तत्क्षत्रियाणाम्। एतानि सर्वाणि यतिप्रबलछन्दांसि अथवा यतिप्रबलवृत्तानि एतानि। अस्तु अत्र यतिस्थानं नियतं तन्नाम तत्र 4 वर्णानानन्तरं विरामः अथवा विच्छेदः अस्माभिः कर्तव्यः। अस्तु एतत् ज्ञातं वा? इतोपि किञ्चिदिव यतिनियमः तत्र नागतः अत्र आगतः किमर्थम्? वयं किञ्चित् तस्य हृदयं यदि वयम् अवगच्छामः तर्हि अन्यत्रापि अस्माकं मनः सम्यक् प्रसरेत् अथवा बुद्धिः सम्यक् प्रसरेत्। इदानीम् उपजातौ यतिनियमः न कृतः अत्र कृतः। उभयत्रापि अक्षराणि 11 एव। शालिन्याम् 11 अक्षराणि उपजातो रथोद्धतायां वा 11 अक्षराणि। तत्र यतिनियमः कृतः अत्र न कृतः किमर्थम्? तत्र यदि आवश्यकी वा उपजातौ न आवश्यकी वा इति। तर्हि यतिः इति या परिकल्पना वर्तते तस्याः किञ्चित् रहस्य अथवा हृदयं किञ्चित् प्रविशेम। इदानीं वस्तुतः गतिः इत्युच्यते खलु। गतिः प्राधान्येन द्विविधा द्रुता विलम्बिता च। इदानीं यदा तावत् गुरुवक्षराणि वयं प्रयुञ्ज्महे गुरुवक्षराण्येव ना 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 इति गुरुवक्षराणि प्रयुञ्ज्महे तदा गतिः कीदृशी द्रुता वा विलम्बिता वा? विलम्बिता भवति। यदा लघ्वक्षराण्येव प्रयुञ्ज्महे एवं खलु तदानीं द्रुता गतिः। एवञ्च लघुबाहुल्यं द्रुतगतिरित्युच्यते। गुरुबाहुल्यं गुरुबहुलत्वं विलम्बिता गतिः इत्युच्यते। विलम्बिता गतिरित्युच्यते।
उभयोः सम्मिश्रणं गुरुबाहु नैरन्तर्येण गुरुवर्णाः अपि न भवन्ति, नैरन्तर्येण लघुवर्णाः अपि न भवन्ति इति सम्मिश्रणं। गुरुद्वयं लघुः, पुनरेकः गुरुः, पुनर्लघुः, सम्मिश्रणं मिश्रगतिरित्युच्यते। उभयोः मिश्रणम्। अवगतं वा? इदानीम् अत्र कश्चित् कान्त इत्यत्र पश्यन्तु। कश्चित् कान्त का गतिः? विलम्बिता गतिः। गुरुचतुष्टयं वर्तते। विरह गुरुणा द्रुतत्वं जातं। पञ्च लघुवर्णाः युगपत् प्रयुक्ताः। अन्ते पुनः गुरुः। विरह गुरुणा स्वाधिकारात् प्रमत्तः, विलम्बः इत्यपि न, द्रुतः इत्यपि न, मिश्रा गतिः। अवगतं? द्रुतविलम्बितगतिः, मिश्रगतिः। इदानीम् अत्र वीक्षतां, गतिभेदस्थानं यद्भवति तत्र यदा वयम् एतत् कुर्मः, यानचालनं कुर्मः, गतिभेदस्थाने गेर् चेञ्ज् कर्तव्यं भवति। एवं गेर् चेञ्ज् करणावसरे ब्रेक् अपि वयं नुदामः, एवं किल? तन्नाम यदा तावत् कश्चन वेगः अस्माभिः परिवर्त्यते तत्र कश्चन विरामोऽपि अस्माभिः आस्थेयः। इदानीम् अन्यद् वृत्तं वीक्षतां, यथा रथोद्धता वृत्तं। कथं गतिः रथोद्धता वृत्तस्य? ना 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 इति गतिः। अत्र वीक्षतां, कुत्रापि ना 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 इत्यत्र लघुत्रितयं युगपत् समागतम्। तदपहाय ततोपि अधिकम् एकमेव, तन्नाम गुरूणामेव बाहुल्यं, लघूनामेव बाहुल्यम् इति तु न वर्तते, एवं खलु? तस्मात् हेतु अत्र सन्तुलितत्वम् अस्ति इति कृत्वा यतेरावश्यकता न वर्तते, एवं। एतत् तावत् एतेषु यथा इदमुक्तं शालिनी नाना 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 इत्यत्र तावत् नाना नाना इति आदौ पञ्चाक्षराणि गुरूणि। अतः किञ्चित् वस्तुतः रिदम् इति यदुच्यते तदर्थम् एतद् यतिः इति उच्यते। तत्रापि गतिभेदस्थानं यद्भवति तत् समीपे एव यतिस्थानमपि भवति। एतदस्माभिः झटिति, तन्नाम यदि वयं हृदयं गत्वा पद्यस्य गतिं सम्यक् यदि वयम् आत्मसात् कुर्मः, स्वाधीने कुर्याम, तदानीम् अस्माभिः एतत् झटिति ग्रहीतुमपि शक्यते। तदेव वसन्ततिलकापि वीक्षतां, नाना नना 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 नना। अत्रापि गुरुबाहुल्यं लघुबाहुल्यं वा न भवति। एतत् तावत् पर्यन्तमपि आवश्यकं। वस्तुतः इदानीं विलम्बिता गतिः अस्माकं कदा भवति? गुरुबाहुल्य विलम्बितगतिः न। केषु भावेषु अस्माकं गतिः विलम्बिता भवति? दुःखातिशये विलम्बिता भवति, करुणा, अथवा कदाचित् वयं किम् अत्यन्तम् आत्मानं एवं दुर्बलं मन्यामहे, एवं खलु? तदानीम् एतद् भवति। द्रुतगतिः कदा कदा भवति? क्रोधे, एवं खलु? अतः वीक्षतां, न खलु बाणः सन्निपात्योऽयमस्मिन्। कश्चन हरिणः धावन् वर्तते, अयं राजा मोक्तुं, शरं मोक्तुं सज्जः अस्ति। तस्मिन् स्थाने न मोक्तव्यो बाणो इत्युच्यते चेत् न मोक्तव्यो बाणो इत्यत्रापि किञ्चित् वृत्तमस्ति एव। किं वृत्तं तत्? शिखरिणी इति वृत्तं। शिखरिण्याः तत्र गतिः वीक्षतां, न ना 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 ना, बहु स्लो गच्छति। रसैरुद्रैश्चिन्ना न ना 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 ना, तदनन्तरं धृतत्वं प्राप्यते। ना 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 इति भवति। न मन्त्रं नो यन्त्रम् अथवा कुपुत्रो जायेत क्वचिदपि कुमाता न भवति इति वा भवति। भवतु। अथवा अत्र उत्तर भवभूते शिखरिणी निरर्गलतरङ्गिणी इति भवभूते शिखरिणी अत्यन्तं स्तूयते।
क्षेमेन्द्रः कथयति भवभूते शिखरिणी निरर्गलतरङ्गिणी इति। तत्र शिखरिणी पद्यानि अत्यन्तं प्रसीदन्ति। विनिश्चेतुं शक्यो रामः सीतायाः स्पर्शसुखम् अथवा स्पर्शस्य यः आप्लावः भवति अनुभवन् सः कथयति विनिश्चेतुं शक्यो न सुखमिति वा दुःखमिति वा तदपि तव स्पर्शे स्पर्शे मम हि परिमूढेन्द्रियगणः इति कथयति। वीक्षतां तत्र तावत् मान्द्यं तत्र त्वरितत्वं न भवति, अनुरागस्य पराकाष्ठा सा। एवं खलु तादृशप्रसङ्गेषु शिखरिणी वृत्तं प्रसीदति। एवं अथवा शोकः करुणरसो वा भवतु अथवा समर्पणभावो वा भवतु, तादृशेषु शिखरिणी वृत्तं प्रसीदति। यदा तावत् त्वरितता आवश्यकी तदानीं मालिनी वृत्तं प्रसीदति। एवञ्च एतदपि गतिभय अस्माभिः वृत्तस्य गतिः अस्माभिः सम्यक् स्वाधीनीकर्तव्या। अस्तु, अतः सर्वत्रापि अस्माभिः किञ्चन वृत्तम् अस्माभिः यदा नूतनम् अस्माभिः अभिज्ञायते तर्हि प्रथमं कत्यक्षराणि तस्य रूपं किमिति प्रथमः अंशः, द्वितीयः क्वापि यति नियमः क्वाप्यस्ति किं न वा इत्यपि द्रष्टव्यम्। अस्तु, ह्यः किञ्चित् होम्वर्क् दत्तमासीत् खलु, पद्यानि विलिखितानि। ह्यः एतावत्पर्यन्तं यैः श्रावितानि तेभ्यः अन्ये इदानीं श्रावयन्तु। नूतनानाम् अवसरः, नूतनानाम् अवसरः। इन्द्रवंश। नमामि कृष्णं वसुदेवपुत्रं स्तवीमि बालं हृदयारविन्दे भजामि देवं मनसा सदालं स्मरामि गोपी जनवन्दितं तं। सम्यक् सम्यक्। वृत्तं किं जातमिदम्? इन्द्रवंशं। ननान इति यदा उच्यते तदानीं तावत् इन्द्रवंश इन्द्रवज्र उभेपि निर्गते। इन्द्रः निर्गतः, उपेन्द्रस्यैव अवसरः इदानीं। लघ्वादिः यदा क्रियते तदानीम् इन्द्रः गतः। इदानीम् उपेन्द्रवज्रा वा वंशस्थं वा इति पुनर्द्रष्टव्यम्। अवगतम्? अथ झटिति अस्माभिः कथं चिन्तयितुं शक्यते इति पुनः श्राव्यताम्। इदानीं स्वयं कथयतु यत् पद्यं तावत् अनवद्यम्। इदानीम् अभिज्ञानं कर्तव्यं, किं वृत्तमिति अभिज्ञातव्यम् अस्माभिः। अस्तु, पुनः श्रावयतु। नमामि कृष्णं वसुदेवपुत्रं स्तवीमि बालं हृदयारविन्दे भजामि देवं मनसा सदालं स्मरामि गोपी जनवन्दितं तं। किं वृत्तं स्वयं कथयतु। अन्ये कथयन्तु। तत्र वंशस्थं वा उपेन्द्रवज्रा वा इत्येव, अन्यद्वयं निर्गतम्। तत्र एकादश अक्षराणि भवन्ति वा? अन्ते वसुदेवपुत्रकम् इति किमपि यदि कृतमभविष्यत् तर्हि तत् उपेन्द्रवज्रा भवति। न, वंशस्थं। एतत् अनवद्यं पद्यं सुन्दरम्। अन्ये श्रावयन्ति। रक्तवर्णमुकुशातिसुन्दरं विघ्नराजकविराजमानितुम् अन्तराजकलिते च पर्वते इन्द्रशस्त्रमिव नाशितं भजे। इन्द्रशस्त्रमिव नाशितं भजे। सम्यक् सम्यक्। तन्न वृत्तनिर्वाहः कृतः वर्तते, क्वचित् केचन अंशाः समीकर्तव्याः। अस्तु, अधुनैव कथयामि किञ्चित्, उपविश्यतां। सम्यक्। इदानीं कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः
आराद्भार्यो आराद् इति दूर इत्यर्थे केवलमहम् एतदर्थं वदन्नस्मि समीपभार्या इति न। एवं दूरभार्यः इति कः इच्छति आराद्भार्यो इति कुर्वन् अस्मि एतत् युज्यते किम् अयं विसन्धिदोषः इत्युच्यते अपि च इदानीं सन्धिकार्यं मया कर्तव्यं प्रमत्त आराद्भार्यः इति यदा क्रियते तदानीम् अत्र किं जातं प्रमत्तः इति कृत्वा आराद्भार्यः इति क्रियते चेत् पद्येषु सन्धिकार्यम् अवश्यं कर्तव्यम् सन्धिकार्यं पद्येषु अवश्यं कर्तव्यं सन्धिमकृत्वा पद्यं एतत् न भवति तत् ग्राह्यं न भवति मतभेदः स्यात् इति अहं चिन्तयामि यतः इदानीं पूर्वार्धे उत्तरार्धे च तथा नियमः इति कतिपये वर्णयन्ति पादान्तत्वात् तथा न भवति खलु तत्र विसन्धिदोषः न भवति तत्र यदि एवं क्रियते प्रमत्त इति तत्र स्थापनीयं लघुता भवति अन्ते गुरुः तत्र पादान्ते तु गुरुरेव भवति प्रमत्त आराद्भार्यः इति यदा क्रियते एतत् पादान्ते वा पादान्ते गुरुः इति कश्चन नियमः वर्तते इदानीं तेन वयं समन्वयं साधयितुं शक्ष्यामः इति अथवा परन्तु अयं नियमः एतेषु वृत्तेषु तन्नाम यत् वसन्ततिलकापर्यन्तेषु निर्यतिकेषु वृत्तेषु ओजपादान्तेषु अपि सम्भवति परन्तु एतेषु वृत्तेषु यत् मालिन्यादिषु सयतिकेषु वृत्तेषु वापादान्ते इति नियमः युग्मपादयोः सेकेंड एंड फोर्थ ओज युग्म ज्ञायते खलु ऑड इवन युग्मपादयोरन्ते एव सः नियमः युज्यते न तु ओजपादयोरन्ते आर्यादिषु तथा न भवति आर्यादिषु न भवति तत्र विसन्धिर्दोषः एवम् एवं विसन्धिर्दोषः एव भवति यथा आर्यायां मात्रागणना अपि भवति तस्मात् हेतोः तत् भवति अपि च तत्र सर्वत्रापि भवन्तः पठनपद्धतिं पश्यन्तु वस्तुतः द्वितीयपादान्ते एव विरामः प्रथमपादान्ते विरामः न भवति प्रथमपादान्ते विरामः कश्चित् कान्त विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेन हस्तञ्जनितमहिमा वर्षभोग्येन भर्तुः अतः सहजगुरुः एव तत्र स्थापनीयः लघुं गुरुं कृत्वा तन्न पादान्ते विद्यमानः लघुः गुरुर्भवति इति यः नियमः सः ओजपादयोरन्ते अस्माभिः नाश्रयणीयः कुत्र एतेषु वृत्तेषु मालिन्यादिषु सयतिकेषु वृत्तेषु मालिन्यादिषु इत्यनेन अभिप्रायः गृहीतः इति मन्ये येषु वृत्तेषु प्रतिपादं 15 तदधिकानि वा अक्षराणि भवन्ति तेषु वृत्तेषु युग्मपादयोरेव अन्ते अस्माभिः वा पादान्ते इति नियमः अस्माभिः आश्रयणीयः अवगतं खलु तथा महाकवीनां प्रयोगान् पश्यन्तु यथा इष्टे वस्तुन्युपचितरसा प्रेमराशी भवन्ति इति तत्र कृतमस्ति तेन कविना परन्तु प्रेमराशी भवन्ति इति यदस्ति एतत् चतुर्थपादस्य अन्ते तेन कृतं वर्तते अथवा एतदपि यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया उत्तरत्र संयोगः सम्पादितः स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु तत्र लघुः वापादान्ते इति नियमेन गुरुर्भवति अवगतम् एते येषां तावत् इदमिदानीं छन्दोङ्गणे प्रवेशः तेषाम् इदं किञ्चित् क्लेशाय भवेत् अयम् अंशः स्फुटीभूतः इति विश्वसिमि भवन्तः काव्यानि तथा यदि पौनः पुण्येन अवलोकयन्ति तदानीम् इदम् अत्यन्तं दृढीभविष्यति अस्तु अन्यः कोऽपि किमपि श्रावयितुम् इच्छति सीता स्वयंवर सन्दर्भं पराक्रमं राजरतेरपश्यन्
सुरासुरा झर्झरिताः क्षणार्धं जर्जरिता हम्म। न तु झर्झरिता इति न वर्तते जर्जरिता इति शब्दः जर्जरिताः क्षणार्धम् हा। उपस्थिताः सर्वजनाः सभायाम् उपस्थिताः सर्व जनाः जनाः सभायां सभायां दिग्भ्रान्तभग्नातिविभक्तशीर्षाः सम्यक् सम्यक् सा दिग्भ्रान्तभग्ना विभक्तशीर्षाः दिग्भ्रान्तभग्नाति किञ्चिदिव समासः पुनः कर्तव्यः भविष्यति अतिविभक्तः भवतु हा। सुविभक्त इति किमपि प्रविभक्त दिग्भ्रान्तभग्ना प्रविभक्त प्रविदीर्णशीर्षाः इति किमपि कर्तुमपि शक्यते अस्तु सम्यक् किं वृत्तम् एतद् उपजातिः उपजातिः अन्तिमपादः इन्द्रवज्र उपेन्द्रवज्रयोः उपजातिः प्रायः आद्याः त्रयः पादाः उपेन्द्रवज्रया वर्तन्ते प्रथमः पादः इन्द्रवज्र एवञ्च अनयोः मिश्रणं कृतमिति कृत्वा उपजातिः सा सम्यक् सुष्ठु अन्यत् किमपि दर्शयामि बहुधात्र मन्दिरं तत्र चित्र अतिविचित्र निर्मितं तत्र चित्र अतिविचित्र तत्र निर्मितं चित्र हा। तत्र चित्र अतिविचित्र निर्मितं तद् विसन्धिदोषः पुनश्च एकमक्षरम् अधिकं संवृत्तं तत्र चित्र तिविचित्र अकारः तदानीम् अक्षरगणना सम्यक् भवति तत्र चित्र तदानीम् एकमक्षरं न्यूनं भवति दर्शयामि बहुधात्र मन्दिरं तत्र चित्र अतिविचित्र निर्मितं शिल्पिहस्तकटिदिव्यपुण्यदं जीवनस्य कृति तत्र दर्शितं जीवनस्य कृति तत्र दर्शितं तद् भाषादोषाः दूरीकर्तव्याः व्याकृते कृति इति नपुंसकं न भवति स्त्रीलिङ्गे भवति तदानीं दर्शिता इति भवेत् कृतिः इति सविसर्गं प्रयोक्तव्यं तदा छन्दोभङ्गः इदानीम् अत्र विसन्धि इति दोषः इति खलु इदानीं कदाचित् गुणः सिद्धः भवति इदानीम् उदाहरणार्थं हर इव हरेः स्मृतिः इति हर इव हरेः स्मृतिः इति किञ्चित् कश्चन पाठः अत्र हर इव इत्यस्य खलु अत्र गुणः भवेत् किन्तु गुणः असिद्धः लोकशाकल्यस्य इति उपाद्यमस्ति खलु इदानीं तत्र विसन्धिः तु भवति न न न इदानीं सन्धिकार्यं कृतमेव असिद्धत्वात् सन्धिकार्यप्रसङ्गः न वर्तते असिद्धत्वात् तर्हि तत्र न दोषाय यथा अयं कविरेव नीलकण्ठदीक्षितः किं दम्पतिमिति ब्रूयाम् उताहो दम्पती इति प्रायुङ्क्त एवं खलु तस्मात् तत्र सन्धिः न भवति तत्र दोषो नास्ति तद्दोषः नियमः तथैव अस्ति एवं खलु तस्मात् तादृशप्रसङ्गेषु अस्माभिः तथैव प्रयोक्तव्यं तत्र पुनः सन्धिकार्यं कृत्वा दम्पती इति न कर्तव्यम् अस्तु सा कृष्णवर्णनयनाति सुन्दरी हंसगामिनि विचक्षणामती योषितासु मृगरीव चञ्चला रामबाणसदृशेन ईक्षते अस्तु छन्दो नियमः सुसाधितः किञ्चित् क्वचित् भाषादोषाः परिष्कर्तव्याः तृतीयपादे आरोग्य योषितासु योषितासु योषिता इति शब्दः नास्ति आपञ्चैव योषा इति शब्दः वर्तते योषित् इति तकारन्तः शब्दः वर्तते योषित् शब्दस्य योषित्सु इति सप्तमी बहुवचनं भवति योषा शब्दस्य योषासु योषितासु इति आपञ्चैव हलन्तानां यथा वाचा दिशा दिशा इति कश्चित् मार्गः वर्तते परन्तु ते मार्गाः नाश्रयणीयाः पुनः पूर्णं पद्यं स्थापयतु कृष्णवर्णनयनाति सुन्दरी हंसगामिनि विचक्षणामती हंसगामिनि तत्रापि हंसगामिनि इति सम्बोधनं भवति अथवा गामिन् इति पुल्लिङ्गे सप्तमी एकवचनं भवति अतः किञ्चित् तत्र अन्वयक्लेशः भवति
ते भाषादोषाः किञ्चित् परिष्कर्तव्याः। तथा च इतोपि एतदर्थं कथयामि, कृष्णवर्णनयना इत्यस्ति खलु। इदानीं कृष्णशब्दः कृष्णवर्णं बोधयति, अतः पुनः वर्णशब्दः न योजनीयः, तत्र स्वारस्यं हिनस्ति पुनः सः शब्दः यदि योज्यते। एतत् तन्नाम अस्माकं लक्ष्यं तथा भवेत्, कदाचित् मध्ये भवतु नाम। अतः इदानीं कृष्णनेत्रः इत्युच्यते चेदेव कृष्णशब्दः किं बोधयति? कृष्णत्वविशिष्टं नेत्रमेव बोधयति। कृष्णवर्णनेत्रः इति उच्यते चेत् स्वारस्यं ह्रसति। अतः तादृशेषु अंशेषु अपि अस्माभिः अवधातव्यं भवतु। अधुना समयः भोजनस्य कालोऽयं भोक्तुं तस्मात् पश्चात् भोजनस्य समयः। अस्तु, पश्चात् पुनः 2:30 वादने